आशीर्वादं ददातु। अस्माकं सर्वः यत्नशीलः प्रेरणः च कुरु। अस्माकं सर्वेषु कर्मसु मार्गदर्शनं कुर्वन्तु। शान्तिः जगति राज्यं करोतु। वयं भारतीयाः सर्वे परस्परं भ्रातः। अस्माकं मातृभूमिः प्राणेभ्यः नमस्ते। मम नाम प्रतीक्षा अहं दशमकक्षायां विभागे पठामि। अद्यतनवार्ताः। ब्रज़ील् देशस्य विदेशमन्त्री मौरिजियो इत्येषः यः चतुर्दिवसीय भारतयात्रायाः कृते नवदिल्ल्यां सम्प्राप्तवान्। जम्मूकश्मीरे आगामि विधानसभानिर्वाचनस्य कृते अभ्यर्थिनां नाम अन्तिमरूपप्रदानाः शुभेन। सुप्रभातम्। मम नाम रमेश। अहं दशमी कक्षायां विभागे पठामि। अद्य अहम् अत्र संस्कृतभाषायाः महत्त्वम् इति विषये वक्तुम् इच्छामि। संस्कृतभाषा अस्माकं भारतदेशस्य प्राचीनभाषा अस्ति। प्राचीनकाले सर्वे एव भारतीयाः संस्कृतभाषायाः एव व्यवहारं कुर्वन्ति स्म। संस्कृतभाषा सर्वभाषाणां जननी अस्ति। संस्कृतभाषा सुरसा सुबोधा सरला च सन्ति। सर्वे प्राचीनग्रन्थाः चत्वारो वेदाश्च संस्कृतभाषायामेव सन्ति। कालिदासस्य भाणस्य भासस्य इत्यादि कवीनां च साहित्यरचनाः संस्कृतभाषायां सन्ति। वाल्मीकिरामायणं महर्षि महाभारतं भास्कराचार्यस्य गणितग्रन्थाः अपि संस्कृतभाषायाम् एव सन्ति। संस्कृतभाषा भारतराष्ट्रस्य एकतायाः आधारः